वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वतीपरमेश्वरौ। नमो नमः नमः सर्वेभ्यः। भवतां सर्वेषां हार्दं हार्दं स्वागतं व्याहृत्य अहम् अजित् कुमार साहू अधुना भवतां पुरस्तात् एसएसबी पीजीटी संस्कृत प्रश्नपत्रं प्रस्तौमि। आदर्शप्रश्नपत्रं वर्तते। प्रायः अत्र 30 प्रश्नाः सन्ति। नूतनाः प्रश्नाः अत्र वर्तन्ते। परीक्षार्थिनां कृते उपकाराय कल्पते। तत्र केचन प्रश्नाः भवतां कृते उपयोगिनः इति धिया ते एव आलोच्यन्ते। तत्र हिब्रू भाषा वर्तते। पश्यतु, हिब्रू भाषा इति भाषाविज्ञानस्य प्रश्नः। पुनः प्रश्नः अपि अस्ति, वाचकशब्दात् वाच्यार्थप्राप्तये का शक्तिः सहकरोति। पुनः कुशीदं कस्य वर्णस्य धर्मः वर्तते। कुशीदम् इति वर्णाश्रमधर्मविषये धर्मशास्त्रस्य प्रश्नः। तर्हि एसएसबी पीजीटी पाठ्यक्रमाधारेण अत्र 30 प्रश्नाः सन्निवेशिताः सन्ति। सर्वेपि प्रश्नाः महत्त्वपूर्णाः, अतः भवन्तः ससावधानम् अवलोकयन्तु। तर्हि तत्र प्रथमः प्रश्नः अस्ति, ताण्ड्यब्राह्मणेन सह सम्बद्धः वेदः। ताण्ड्यब्राह्मणेन सह सम्बद्धः वेदः कः? तर्हि ताण्ड्यब्राह्मणः कस्मिन् वेदे वर्तते? वयं जानीमः, ताण्ड्यब्राह्मणः सामवेदे अस्ति। तर्हि सामवेदः एतत् सम्यक् उत्तरं भविष्यति। तदनु प्रश्नः अस्ति, प्रधन ऊढवान् इत्यत्र शुद्धम् अस्ति, सन्धिविषयकप्रश्नः। प्रादुहोढोढेशैशेषु इति वार्तिकम् अस्ति। तर्हि धन ऊढः यदि भवति तर्हि तत्र प्रौढः इति रूपं भवति। परन्तु यदि प्रधन ऊढवान् इति प्रश्नः आगच्छति तर्हि अत्र शुद्धं किं भविष्यति? अत्र प्रोढवान् इति शुद्धम् उत्तरं भविष्यति, न तु प्रौढवान्। एतत् अशुद्धं भविष्यति, प्रोढवान्। तत्र अस्ति कश्चन नियमः अस्ति, अर्थवद्ग्रहणे नानार्थकस्य ग्रहणं। तर्हि अर्थवान् यदि शब्दः तत्र गृह्यते तर्हि ऊढ इति क्तप्रत्ययान्तशब्दस्य ग्रहणं कृतं, न तु क्तवतु प्रत्ययान्तस्य। अतः तवत् प्रत्यययोगेन तत्र ओ इति भवति, न तु औ। गुणादेशः भवति, प्रोढवान् इति। तदनु प्रश्नः अस्ति, मनुस्मृतौ कति अध्यायाः सन्ति? अध्यायसङ्ख्या का? तर्हि मनुस्मृतेः अध्यायसङ्ख्या वर्तते 12। तर्हि एतस्य सम्यक् उत्तरं भवति 12। मन्त्रब्राह्मणयोः वेदनामधेयम् इति कुत्र उक्तं वर्तते? इयं पङ्क्तिः कुत्र अस्ति? ब्राह्मणग्रन्थसम्बद्धा इयम् उक्तिः। मन्त्रब्राह्मणयोः वेदनामधेयम् इति कुत्र उक्तमस्ति? एतस्य उत्तरं भवति आपस्तम्भश्रौतसूत्रे। तदनु प्रश्नः अस्ति, किरातार्जुनीयमहाकाव्यस्य पङ्क्तिः विद्यते। एतासु पङ्क्तिषु किरातार्जुनीयमहाकाव्यस्य पङ्क्तिः का? तर्हि अत्र किरातार्जुनीयमहाकाव्यस्य पङ्क्तिः वर्तते, सहसा विदधीत न क्रियाम् इति। तदनु प्रश्नः अस्ति, कुसीदं कस्य वर्णस्य धर्मः? पश्यतु, वर्णाश्रमधर्मविषये एकः प्रश्नः आगमिष्यति अवश्यं। मनुस्मृति भवतु, याज्ञवल्क्यस्मृति भवतु, कौटिल्य अर्थशास्त्र भवतु, कौटिल्य अर्थशास्त्रम् अवश्यं पठनीयं भवद्भिः। तत्र ब्राह्मणस्य के धर्माः, क्षत्रियस्य के धर्माः तत्र उक्तं वर्तते। मनुस्मृति आधारेण अयं प्रश्नः अस्ति, कुसीदम् इति कस्य वर्णस्य? कुसीदं नाम किं? तर्हि न्याय अनुसारेण यद् ऋणं दीयते तस्य ऋणस्य नाम शूधत्वेन तत्र ग्रहणं क्रियते। तर्हि ऋणस्य दानं पुनः ऋणग्रहणम् एतत् सर्वं कः करोति? वैश्यः एव करोति किल। तर्हि कुसीदं कस्य धर्मः अस्ति? वैश्यस्य धर्मः वर्तते। नलचम्पूकाव्यस्य रचयिता कः?
नलचम्पू इति काव्यस्य रचयिता कः वर्तते? तर्हि नलचम्पू इत्यस्य काव्यस्य रचयिता अस्ति त्रिविक्रमभट्टः। त्रिविक्रमभट्टः नलचम्पू इति काव्यस्य रचयिता। तर्हि एतस्य उत्तरं भवति त्रिविक्रमभट्टः। व्यासात् सुमन्तुना कः वेदः अधीतः? तर्हि व्यासदेवस्य तत्र चत्वारः शिष्याः आसन्। व्यासदेवतः कः कं वेदम् अधीतवान्? तर्हि तत्र पैलः ऋग्वेदम् अधीतवान्, वैशम्पायनः यजुर्वेदम् अधीतवान्, पुनः तत्र जैमिनिः सामवेदम् अधीतवान्, तदनन्तरं सुमन्तुः अथर्ववेदम् अधीतवान्। तर्हि सुमन्तुना कः वेदः अधीतः? अथर्ववेदः। भट्टोजिदीक्षितमतेन आभ्यन्तरप्रयत्नः कतिविधः? तर्हि आभ्यन्तरप्रयत्नाः चतुर्विधाः सन्ति। वैयाकरणसिद्धान्तकौमुद्याम् उक्तं वर्तते भट्टोजिदीक्षितमहोदयस्य मतानुसारम् आभ्यन्तरप्रयत्नः चतुर्विधः। वरदराजमहोदयस्य मतानुसारम् आभ्यन्तरप्रयत्नः पञ्चविधः वर्तते। ईषद्विवृतम् इति तद्ग्रहणं भिन्नतया क्रियते। तदनु प्रश्नः अस्ति, वेदपुरुषस्य घ्राणात्मकम् अङ्गम् अस्ति। वेदपुरुषस्य घ्राणात्मकम् अङ्गं किम्? वेदपुरुषस्य घ्राणात्मकम् अङ्गम् अस्ति शिक्षा। शिक्षा घ्राणं तु वेदस्य इति उच्यते खलु। तर्हि शिक्षा वर्तते घ्राणं, व्याकरणं मुखं, ज्योतिषं चक्षुः, छन्दः पादौ वर्तते। पञ्चगङ्गम् इत्यत्र कः समासः? पश्यतु, पञ्च इति शब्दश्रवणेनैव संख्याबोधः भवति। संख्यापूर्वद्विगु इति वयं जानीमः, परन्तु अत्र पञ्चन् इति पदस्य गङ्गा इति पदेन सह समासः भवति। पञ्चानां गङ्गानां समाहारः। तर्हि तत्र नदीभिश्च इति सूत्रेण संख्याशब्दः यदि नदीभिः सह समस्यते तर्हि तत्र अव्ययीभावः भवति। तर्हि एतस्य उत्तरं भवति अव्ययीभावः। पञ्चगङ्गं सप्तगोदावरम् इति, सप्तनदम्। तर्हि एतेषु नाम समस्तपदेषु संख्याशब्दः नदीभिः सह समस्यते, अतः अत्र अव्ययीभावसमासः भवति। तदनु महाकाव्यं स्यात्। महाकाव्यं कीदृशं भवेत्? योगबन्धं, अङ्कबद्धं, सर्गबन्धं, पद्यबन्धं। तर्हि एतस्य उत्तरं भवति सर्गबन्धं। सर्गबन्धु महाकाव्यम् इति उच्यते। प्रत्ययसर्गः कस्मिन् दर्शने वर्तते? कस्य दर्शनस्य सर्गः, कस्य दर्शनस्य विषयः अयं प्रत्ययसर्गः? बुद्धिसर्गः इति उच्यते। तर्हि तत्र प्रत्ययसर्गे तत्र 50 तत्त्वानि तत्र वर्णितानि सन्ति। तर्हि प्रत्ययसर्गः कस्य दर्शनस्य विषयः? साङ्ख्यदर्शनस्य विषयः। तर्हि एतस्य उत्तरं भवति साङ्ख्य। साबरभाष्ये ब्राह्मणग्रन्थस्य प्रतिपाद्यविषयः अनुक्तः वर्तते। तर्हि तत्र साबरभाष्ये ब्राह्मणग्रन्थस्य प्रतिपाद्यविषयः अनुक्तः वर्तते। अनुक्तः कः? विधिः, पराकल्प, निर्वचनं, प्रशंसा। तर्हि अत्र पराकल्प इति अनुक्तं वर्तते, अनुक्तविषयः वर्तते। कविडिण्डिमः कः? कविडिण्डिमः कः वर्तते? कृष्णानन्दः, जीवदेवः, रायदिवाकरः, विश्वनाथः। तर्हि एतस्य उत्तरं भवति जीवदेवाचार्यः। जीवदेवः कविडिण्डिमः वर्तते। कविडिण्डिमः जीवदेवाचार्यः। नाटकस्य निर्वहणे सन्धौ कः रसः भवेत्? तर्हि निर्वहणे सन्धौ अद्भुतरसः योजनीयः भवति। नाटकलक्षणे एव उक्तं वर्तते निर्वहणे अद्भुतरसः भवति इति। तर्हि अत्र अद्भुतरसः इति समीचीनम् उत्तरं भवति। सर्वस्मिन् आत्मा अस्ति। अत्र कीदृशः आधारः? सर्वस्मिन् आत्मा अस्ति। आधारः त्रिविधः वयं जानीमः। अभिव्यापक, औपश्लेषिकः, वैषयिकः, अभिव्यापकः। तर्हि सर्वस्मिन् आत्मा अस्ति इत्यत्र आधारः कीदृशः? अभिव्यापकः आधारः भवति। अभिव्याप्नोति इति अभिव्यापकः। पञ्चतन्त्रे तृतीयं तन्त्रं वर्तते। पञ्चतन्त्रं विष्णुशर्मणा विरचितं, पञ्चभिः तन्त्रैः निबद्धं, तन्त्राख्यायिका इति नाम्ना प्रसिद्धं। तर्हि तत्र तृतीयं तन्त्रं किं? तृतीयं तन्त्रं वर्तते काकोल्लुकीयम् इति। रघुवंशे कतीनां राज्ञां वर्णना विद्यते? रघुवंशे
तत्र कति राजानः उल्लिखिताः सन्ति, कतीनां राज्ञां वर्णना तत्र क्रियते ग्रन्थकारेण, तर्हि एतस्य सम्यक् उत्तरं भवति 29। वाचकशब्दात् वाच्यार्थप्राप्तये का शक्तिः सहकरोति। वयं जानीमः शब्दः तत्र त्रिविधः, वाचकः, लाक्षणिकः, व्यञ्जकः। तर्हि तत्र वाचकशब्दात् वाच्यार्थः, लाक्षणिकशब्दात् लक्ष्यार्थः, व्यञ्जकशब्दात् व्यङ्ग्यार्थः। वाचकशब्दात् वाच्यार्थप्राप्तये अभिधाशक्तिः सहकरोति, पुनः लाक्षणिकशब्दात् लक्ष्यार्थप्राप्तये लक्षणाशक्तिः सहकरोति, व्यञ्जकशब्दात् व्यङ्ग्यार्थप्राप्तये व्यञ्जनाशक्तिः सहकरोति। तर्हि एतस्य उत्तरं भवति अभिधा। वाचकशब्दात् वाच्यार्थप्राप्तये अभिधाशक्तिः सहकरोति। सामवेदे कति मन्त्राः सन्ति? मन्त्रसङ्ख्या का सामवेदस्य? तर्हि सामवेदस्य मन्त्रसङ्ख्या वर्तते 75,1800, 1875। पुराणलक्षणेषु न गण्यते। सर्गश्च प्रतिसर्गश्च वंशमन्वन्तराणि च वंशानुचरितं चेति पुराणं पञ्चलक्षणं। तर्हि तत्र पुराणलक्षणेषु गणना नास्तिकस्य विसर्गस्य गणना न भवति। तत्र प्रतिसर्गः अस्ति, सर्गः अस्ति, वंशः वर्तते, परन्तु विसर्गः नास्ति। ऋग्वेदस्य तृतीयमण्डले कः ऋषिः? ऋग्वेदस्य तृतीयमण्डलस्य ऋषिः कः? तर्हि तृतीयमण्डलस्य ऋषिः वर्तते विश्वामित्रः। सग्रुवीवा अभाव कामभ्रु इति सूत्रम् उक्तमस्ति। तर्हि वि इति आगच्छति विश्वामित्रः। तर्हि विश्वामित्रः तृतीयमण्डलस्य ऋषिः वर्तते। बुद्धचरितस्य अंगिरसः कः? बुद्धचरितम् इति महाकाव्यं वर्तते, अश्वघोषस्य कृतिः इयं। तत्र बुद्धचरिते अंगिरसः कः? बुद्धचरितस्य अंगिरसः शान्तः वर्तते, शान्तरसः। हिब्रू भाषा कीदृशी वर्तते? हिब्रू भाषा योगात्मकः, योगात्मकः, वियोगात्मकः, संयोगात्मकः। तर्हि तत्र हिब्रू भाषा वियोगात्मक वर्तते। भाषापरिवारस्य विषयः अवश्यं पठनीयाः। तत्र भारोपीयभाषापरिवारे काः काः भाषाः आगच्छन्ति, भाषाणां तत्र वर्गीकरणं कृतं वर्तते। अयोगात्मक, योगात्मक, संयोगात्मक, वियोगात्मक भेदेन तत्र प्रतिनिधिभाषा का, तद्विषयेपि आलोचना अस्माभिः करिष्यते आगामिन्यां कक्षायां। कस्य वेदस्य आरण्यकः नास्ति? आरण्यकग्रन्थः कस्य वेदस्य न वर्तते? ऋग् यजुः साम अथर्व। तर्हि अथर्ववेदस्य आरण्यकं नास्ति। सर्वेषां वेदानाम् आरण्यकग्रन्थः प्राप्यते, परन्तु अथर्ववेदस्य आरण्यकः नास्ति। बृहत्त्रयां न गण्यते। बृहत्त्रयां कस्य गणना न भवति? कुमारसम्भवं, नैषध्यचरितं, शिशुपालवधं, किरातार्जुनीयं। तर्हि एतस्य सम्यक् उत्तरं भवति कुमारसम्भवं। कुमारसम्भवं, रघुवंशं, मेघदूतं तत्र लघुत्रयां गण्यन्ते। तर्हि कुमारसम्भवम् अत्र सम्यक् उत्तरं भवति। अभिज्ञानशाकुन्तलस्य विदूषकः कः? विदूषकः कः अभिज्ञानशाकुन्तले वर्तते? तर्हि एतस्य सम्यक् उत्तरं भवति माधव्यः। माधव्यः अभिज्ञानशाकुन्तलस्य विदूषकः वर्तते। पीताम्बरः इत्यत्र कः समासः? पीतानि अम्बराणि यस्य सः पीताम्बरः, अथवा पीतम् अम्बरं यस्य सः पीताम्बरः। चकार बहुलो द्वन्द्वः स चासौ कर्मधारयः यस्य येषां बहुब्रीहि शेषस्तत्पुरुषो मतः। तर्हि अन्यपदप्रधानः भवति चेत् बहुब्रीहि। तर्हि अत्र पीताम्बरः इत्यत्र बहुब्रीहि, परन्तु पीताम्बरं यदि ददाति, अत्र यदि पीताम्बरम् इति आगच्छति, पीतं च तत् अम्बरं पीताम्बरं, तर्हि अत्र अन्यपदप्रधानः न भवति, परन्तु अत्र विशेषविशेषणसम्बन्धः भवति, उत्तरपदस्य प्रधानता भवति। तर्हि पीताम्बरम् आगच्छति चेत् कर्मधारय, परन्तु पीताम्बरः यदि भवति व्यक्तिविशेषं सूचयति, तर्हि अत्र बहुब्रीहि भविष्यति। वाक्यं रसात्मकं काव्यम् इति कः वदति? तत्र काव्यस्य लक्षणानि अस्माभिः पठनीयानि, अवश्यं पठनीयानि। तर्हि वाक्यं रसात्मकं काव्यम् इति केन उक्तं? मम्मटेन तु उक्तम् अस्ति, तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि।
आनन्दवर्धनः वदति काव्यस्य आत्मा ध्वनिः इति। तर्हि अत्र रससम्प्रदायस्य भरतमुनिः वर्तते, विश्वनाथोऽपि रससम्प्रदायस्य अस्ति। तर्हि अत्र वाक्यं रसात्मकं काव्यम् इति कस्य मतं? काव्यलक्षणं कस्य अस्ति? एतत् विश्वनाथस्य मतम् अस्ति। साहित्यदर्पणे अपि उक्तं वर्तते वाक्यं रसात्मकं काव्यम्। एवं प्रकारेण अत्र 30 प्रश्नाः अस्माभिः आलोचिताः। एतेषु प्रश्नेषु अवश्यं 10 प्रश्नाः प्रतिनिधयः भवन्ति, 10 प्रश्नाः परीक्षायाम् आगन्तुम् अर्हन्ति। आगामिन्यां कक्षायां वयं नूतनान् 30 प्रश्नान् आलोचयामः। भवन्तः एतत् सर्वम् अपि सम्यक्तया अवगच्छन्तु। यदि संशयः अस्ति पृच्छन्तु। भवतां कृते मम शुभकामनाः वितन्यन्ते। भवतां सर्वेषामपि मङ्गलं कामये अहम्। भवन्तः सर्वेपि सफलाः भवन्तु। यदि भवन्तः इच्छन्ति एतत् अन्येभ्यः परीक्षार्थिभ्यः प्रेषयन्तु, येन सर्वेपि लाभान्विताः भविष्यन्ति। वयं पुनर्मिलामः। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः।